गत्वा सान्दीपनीमथ चतुष्षष्टिमात्रैः अहोभिः सर्वज्ञस्त्वं सह मुसलिना सर्वविद्यां गृहीत्वा पुत्रं नष्टं यमनिलयनाद अभृतं दक्षिणार्थं दत्वा तस्मै निजपुरमगा नादयन् पाञ्चजन्यम् स्मृत्वा स्मृत्वा पशुपसुदृशः प्रेमभारा प्रणुन्नाः कारुण्येन त्वमपि विवशः प्राहिणोः उद्धवं तं किञ्चामुष्मै परमसुहृदे भक्तिवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रथिमपि शूनं गोकुलं प्राप्य सायं त्वद्वार्ताभिः बहु सरमयामास नन्दं यशोदां प्रातद्दृष्ट्वा मणिमयरथं शङ्किताः पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्यः समीयुः दृष्ट्वा चैनं त्वदुपमलसद्वेषभूषा विरामं स्मृत्वा स्मृत्वा तव विलसितानि उच्चकैः तानि तानि रुद्धालापाः कथमपि पुनः गद्गदां वाचमूचुः सौजन्यादीन् निजपरभिदाम् अपि अलं विस्मरन्त्यः श्रीमन् किं त्वं पितृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हा हरे नाथ पायाः आश्लेषाणाम् अमृतवपुषो हन्त ते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत् कान्तकावाम् रासक्रीडा लुलितललितं विश्लतत्केशपाशं मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गं कारुण्याब्धे सकृदपि समालिङ्गितुं दर्शय इति प्रेमोन्मादाद्भुवनमदन त्वत्प्रियास्त्वां विलेपो एवं प्रायैः विवशवचनैः आकुलाः गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् सोतविज्ञानगर्भैः भूयस्ताभिः मुदितमतिभिः त्वन्मयीभिः वधूभिः तत्तद्वार्ता सरसमनयत् कानिचित् वासराणि त्वत्प्रोद्गानैः सहितमनिशं सर्वतो गेहकृत्यं त्वद्वार्तैव प्रसरति मितः सैव चोत्स्वापलापाः चेष्टाः प्रायः
त्वदनुकृतयः त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयत् उद्धवोऽयम् राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीति त्वं किं मौनं कलयसि सखे मानिनी मत्प्रियेव इत्यादेव प्रवदति सखी त्वत्प्रियो निर्जने माम् इत्थं वादैः अरमयदयं त्वत्प्रियामुत्पलाक्षीम् एष्यामिद्राग अनुपगमनं केवलं आर्यभारात् विश्लेषेऽपि स्मरणसुदृढ सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् संगमो वा वियोगः तुल्यो वा स्यादिति तव गिर सोकरोत् निर्व्यथास्ताः एवं भक्तिः सकलभुवने नेक्षिताः न श्रुता वा किं शास्त्रौघैः किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलात् उद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपते पाहि माम् आमयोगात् नारायण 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 नारायण